नमस्ते प्रिय प्रेक्षकाः। अत श्रीमदा मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् जम्बुद्वीपादिषु भगवत्पूजा इति एकविंशतितम दशकात् समुद्धृतः तृतीयः श्लोकः अहमत्र पठामि। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्दम्। अथ श्लोकस्य पदच्छेदः। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्दम्। अनन्तरं श्लोकस्य अन्वयः। भो भगवन्, दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिवेश्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्धज्ञानप्रदं भवन्दं नरहरिम् अहं ध्यायामि। अन्ते श्लोकस्य सारांशश्च। भो भगवन्, इलावृतभूखण्डस्य दक्षिणदेशे हरिवर्षमिति भूखण्डे प्रह्लादप्रमुखमहात्मभिः सेव्यमानम् उन्नतशान्त्या धवलाकृतिना च परिशुद्धाद्वैतज्ञानप्रदायिनं च भवन्तं नरहरिम् अहं ध्यायामि इति श्लोकस्य सारांशः। धन्यवादः।